श्री परमात्मने नमः। अथातः शोषनिदानं व्याख्यास्यामः इति स्माह भगवान् आत्रेयः। इह खलु चत्वारि शोषस्यायतनानि भवन्ति तद्यथा साहसं सन्धारणं क्षयो विषमासनम् इति। तत्र साहसं शोषस्यायतनम् इति यद् उक्तं तत् अनुव्याख्यास्यामः। यदा पुरुषो दुर्बलो हि सन् बलवता सह विगृह्णाति अतिमहता वा धनुषा व्यायच्छति जल्पति वाप्यतिमात्रम् अतिमात्रं वा भारम् उद्वहति अप्सु वा प्लवते चातिदूरम् उत्सादनपदाघातने वातिप्रगाढम् आसेवते अतिप्रकृष्टं वाध्वानं द्रुतम् अभिपतति अभिहन्यते वा अन्यद्वा किंचित् एवं विधं विषमम् अतिमात्रं वा व्यायामजातम् आरभते तस्यातिमात्रेण कर्मणोरः क्षण्यते तस्य उरः क्षतम् उपप्लवते वायुः। स तत्रावस्थितः श्लेष्माणम् उरःस्थम् उपसंगृह्य पित्तं च दूषयन् विहरति ऊर्ध्वम् अधस्तिर्यक् च। तस्य यः अंशः शरीरसन्धिना विशति तेन अस्य ज्रेम्भाङ्गमर्दो ज्वरश्चोपजायते। यस्त्वामाशयम् अभ्युपैति तेन रोगा भवन्ति उरस्या अरोचकश्च। यः कण्ठम् अभिप्रपद्यते कण्ठस्तेनोद्वंस्यते स्वरश्चावशीदति। यः प्राणवहानि स्रोतांसि अन्वेति तेन श्वासः प्रतिश्यायश्च जायते। यः शिरसि अवतिष्ठते शिरस्तेनोपहन्यते ततः क्षणनाच्चैवोरसो विषमगतित्वाच्च वायोः कण्ठस्य च उद्ध्वंसनात् कासः सततम् अस्य सञ्जायते। स कासप्रसङ्गात् उरसि क्षते शोणितं स्थीवति शोणितागमनाच्च अस्य दौर्बल्यम् उपजायते। एवम् एते साहसप्रभवाः साहसिकम् उपद्रवाः स्पृशन्ति। ततः स उपशोषणैः एतैः उपद्रवैः उपद्रुतः शनैः शनैः उपशुष्यति। तस्मात् पुरुषो मतिमान् बलम् आत्मनः समीक्ष्य तत् अनुरूपाणि कर्माणि आरभेत कर्तुम्। बलसमाधानं हि शरीरम् शरीरमूलश्च पुरुष इति भवति चात्र। साहसं वर्जयेत् कर्म रक्षन् जीवितमात्मनः जीवन् हि पुरुषस्त्वेष्टं कर्मणः फलमश्नुते। सन्धारणं शोषस्यायतनम् इति यद् उक्तं तद् अनुव्याख्यास्यामः। यदा पुरुषो राजसमीपे भर्तुः समीपे वा गुरोर्वा पादमूले द्यूतसभम् अन्यं वा सतां समाजं स्त्रीमध्यं वा समनुप्रविश्य यानैर्वा अपि उच्चावचैः अभियान् भयात् प्रसंगात् ध्रीमत्वात् द्रेणित्वाद् वा
निरुणत्यागतान् वातमूत्रपुरीशवेगान् तदा तस्य सन्धारणात् वायुः प्रकोपम् आपद्यते। स प्रकुपितः पित्तश्लेष्माणौ समुदीर्योर्ध्वम् अधस्तीर्यक् च विहरति। ततश्च अंशविशेषेण पूर्ववच्छरीरावयव विशेषं प्रविश्य स्थूलम् उपजनयति। भिन्नति पूरिशम् उच्छोषयति वा पार्श्वे चातिरुजति अंसावमृद्गाति कंठम् उरश्चावदमति शिरश्चोपहन्ति कासं श्वासं ज्वरं स्वरभेदं प्रतिश्यायं चोपजनयति। ततः स उपशोषणैः एतैः उपद्रवैः उपद्रुतः शनैः शनैः उपशुष्यति। तस्मात् पुरुषो मतिमान् आत्मनः शारीरेषु एव योगक्षेमकरेषु प्रयतेत विशेषेण। शरीरं हि अस्य मूलम् शरीरमूलश्च पुरुषो भवति। भवति चात्र सर्वम् अन्यत् परित्यज्य शरीरम् अनुपालयेत् तद्भावे हि भावानां सर्वाभावः शरीरिणाम्। क्षयः शोषस्यायतनम् इति यद् उक्तं तद् अनुव्याख्यास्यामः। यदा पुरुषः अतिमात्रं शोकचिन्तापरिगतहृदयो भवति ईर्ष्या उत्कण्ठा भयक्रोधादिभिः वा समाविश्यते कृशो वा सन् रुक्षान्नपानसेवी भवति दुर्बलप्रकृतिः अनाहारो अल्पाहारो वा भवति तदा तस्य हृदयस्थायी रसः क्षयम् उपैति। स तस्योपक्षयाच्छोषं प्राप्नोति अप्रतीकाराच्चानुबध्यते यक्ष्मणा यथोपदेक्ष्यमाणरूपेण। यदा वा पुरुषः अतिहर्षात् अतिप्रसक्तभावः स्त्रीषु अतिप्रसङ्गम् आरभेत तस्यातिमात्रप्रसङ्गात् रेतः क्षयम् एति। क्षयम् अपि चोपगच्छति रेतसि यदि मनः स्त्रीभ्यो नैवास्य निवर्तते तस्य च अतिप्रणीतसङ्कल्पस्य मैथुनम् आपद्यमानस्य न शुक्रं प्रवर्तते अतिमात्रोपक्षीणरेतस्त्वात्। तथा अस्य वायुः व्यायच्छमानशरीरस्यैव धमनिः अनुप्रविश्य शोणितवाहिनीस्ताभ्यः शोणितं प्रच्यावयति। तच्छुक्रक्षयात् अस्य पुनः शुक्रमार्गेण शोणितं प्रवर्तते वातानुसृतलिङ्गम्। अथास्य शुक्रक्षयात् शोणितप्रवर्तनाच्च सन्धयः शिथिलीभवन्ति रोक्षम् उपजायते भूयः शरीरं दौर्बल्यम् आविशति वायुः प्रकोपम् आपद्यते। स प्रकुपितो वशिकं शरीरम् अनुसर्पन्नुदीर्य श्लेष्मपित्ते परिशोषयति मांसशोणिते प्रच्यावयति श्लेष्मपित्ते संरुजति पार्श्वे अवमृद्गात्यंसो कंठम् उद्वंसति। शिरः श्लेष्माणम् उपक्लेश्य
प्रतिपूरयति श्लेष्मणा सन्धिश्च प्रपीडयन् करोति अंगमर्दम् अरोचकाविपाको च पित्तश्लेष्मोत्क्लेशात् प्रतिलोमगतत्वाच्च वायुर्ज्वरं कासं श्वासं स्वरभेदं प्रतिश्यायं चोपजनयति सकाश प्रसंगात् उरसि क्षते शोणितं स्थीवति शोणितगमनाच्चास्य दौर्बल्यम् उपजायते ततः स उपशोषणैः एतैः उपद्रवैः उपद्रुतः शनैः शनैः उपशुष्यति तस्मात् पुरुषो मतिमान् आत्मनः शरीरम् अनुरक्षन् शुक्रम् अनुरक्षेत् परा हि एषा फलनिवृत्तिः आहारस्य इति। भवति चात्र आहारस्य परं धाम शुक्रं तद्रक्ष्यम् आत्मनः क्षयो यस्य बहुन् रोगान् मरणं वा नियच्छति। विषमासनं शोषस्यायतनम् इति यद् उक्तं तद् अनुव्याख्यास्यामः। यदा पुरुषः पानाशनभक्ष्यलेह्योपयोगान् प्रकृतिकरणसंयोगराशिदेशकालोपयोग संस्थोपशय विषमाना सेवते तदा तस्य तेभ्यो वातपित्तश्लेष्माणो वैषम्यम् आपद्यन्ते ते विषमाः शरीरम् अनुसृत्य यदा स्रोतसामयनमुखानि प्रतिवार्यावतिष्ठन्ते तदा जन्तुः यद्यत् आहारजातम् आहरति तत्तत् अस्य मूत्रपूरिशम् एवोपजायते भूयिष्ठं नान्यस्तथा शरीरधातुः स पुरीशोपष्टम्भाद् वर्तयति तस्माच्छुष्यतो विशेषेण पुरीशम् अनुरक्ष्यं तथान्येषाम् अतिकृशदुर्बलानां तस्यानापि आयमानस्य तस्य अनाप्यायमानस्य विषमासनोपचिता दोषाः पृथक् पृथक् उपद्रवैः युञ्जन्तो भूयः शरीरम् उपशोषयन्ति तत्र वातः शूलम् अंगमर्दं कंठोध्वंसनं पार्श्वसंवृजनम् अंसावमर्दं स्वरभेदं प्रतिश्यायं चोपजनयति पित्तं ज्वरम् अतिसारम् अंतर्दाहं च श्लेष्मातु प्रतिश्यायं शिरसो गुरुत्वम् अरोचकं कासं च स कास प्रसंगात् उरसि क्षते शोणितं निष्ठीवति शोणितगमनाच्चास्य दौर्बल्यम् उपजायते एवमेते विषमासनोपचितास्त्रयो दोषा राजयक्ष्माणम् अभिनिर्वर्तयन्ति स तैः उपशोषणैः उपद्रवैः उपद्रुतः शनैः शनैः शुष्यति तस्मात् पुरुषो मतिमान् प्रकृतिकरणसंयोगराशिदेशकालोपयोग संस्थोपशयात् अविषमम् आहारम् आहरेत्। भवति चात्र हिताशी स्यान्मिताशी स्यात् कालभोजी जितेन्द्रियः पश्यन् रोगान् बहुन् कष्टान् बुद्धिमान् विषमासनात् एतैः चतुर्भिः शोषस्यायतनैः
उपसेवितैः वात पित्त श्लेष्माणः प्रकोपम् आपद्यन्ते ते प्रकुपिता नानाविधैः उपद्रवैः शरीरम् उपशोषयन्ति तं सर्वरोगाणां कष्टतमत्वात् राजयक्ष्माणम् आचक्षते भिषजः यस्माद्वा पूर्वम् आसीत् भगवतः सोमस्योडुराजस्य तस्माद् राजयक्ष्मेति तस्येमानि पूर्वरूपाणि भवन्ति तद्यथा प्रतिश्यायः क्षवतुः अभीक्षणं श्लेष्मप्रसेकः मुखमाधुर्यम् अनन्नाभिलाषः अन्नकाले चायासः दोषदर्शनमदोषेषु अल्पदोषेषु वा भावेषु पात्रोदकान्नसूपापूपोपदंसपरिवेशकेषु भुक्तवतश्चास्यरल्लासः तथोल्लेखनम् अपि आहारस्यान्तरान्तरा मुखस्य पादयोश्च सोफः पाण्योश्चावेक्षणम् अत्यर्थम् अक्ष्णोः श्वेतावभासता चातिमात्रम् बहवोश्च प्रमाणजिज्ञासा स्त्रीकामता निर्घृणित्वं बीभत्सदर्शनता चास्य काये स्वप्ने चाभीक्ष्णं दर्शनम् अनुदकानाम् उदकस्थानानां शून्यानां च ग्रामनगरनिगमजनपदानां शुष्कदग्धभग्नानां च वनानां क्रेकलासमयूरवानरसुकसर्पकाकोलुकादिभिः संस्पर्शनम् अधिरोहणं यानं वा स्वोष्ट्रखरवराह्यै केशास्थिभस्मतुषाङ्गार राशीनां चाधिरोहणम् इति शोष पूर्वरूपाणि भवन्ति अत ऊर्ध्वम् एकादशरूपाणि तस्य भवन्ति तद्यथा शिरसः परिपूर्णत्वं कासः श्वासः स्वरभेदः श्लेष्माणश्छर्दनं शोणितस्थीवनं पार्श्वसंरोजनम् अंसावमर्दः ज्वरः अतिसारः अरोचकश्चेति तत्रापरिक्षीणबल मांस शोणितो बलवान् अजातारिष्टः सर्वैरपि शोषलिङ्गैरुपद्रुतः साध्यो ज्ञेयः बलवान् उपचितो हि सहत्वात् व्याध्यौषधबलस्य कामं सुबहुलिङ्गोऽप्यल्पलिङ्ग एव मन्तव्यः दुर्बलं त्वतिक्षीणबलमांसशोणितम् अल्पलिङ्गम् अजातारिष्टम् अपि बहुलिङ्गं जातारिष्टं च विद्यात् असहत्वात् व्याध्यौषधबलस्य तं परिवर्जयेत् क्षणेनैव हि प्रादुर्भवन्ति अरिष्टानि अनिमित्तश्चारिष्टप्रादुर्भाव इति तत्र श्लोकः समुत्थानं च लिङ्गं च यः शोषस्यावबुध्यते पूर्वरूपं च तत्त्वेन स राज्ञः कर्तुमर्हति इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने शोषनिदानं नाम षष्ठोऽध्यायः इति श्रीधन्वन्तरिर्पणमस्तु।